शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथम्। श्रीविष्णुसहस्रनाम। श्रीमहादेव उवाच। ब्रह्महत्या सहस्राणां पापं शाम्येत कथञ्चन न पुनस्त्वयविज्ञाते कल्पकोटिशतैरपि। यस्मान् मया कृता परधा पवित्रं स्यात् कथं हरे नश्यन्ति सर्वपापानि तन्मा वद सुरेश्वर। तदाह देवो गोविन्दो मम प्रीत्या यथा यथं। श्रीभगवानुवाच। सदानां सहस्रमे पावनं मत्पदावहं तत्परोऽनुदीनं शम्भो सर्वैश्वर्यं यदिच्छसि। श्रीमहादेव उवाच। तमेव तपसा नित्यं भजामि स्तौमि चिन्तये तेनाद्वितीयमहिमो जगत्पूज्योऽस्मि पार्वती। श्रीपार्वत्युवाच। तन्मे कथय देवेश यथाहमयि शङ्कर सर्वेश्वरि निरुपमा तव स्यां सदृशी प्रभो। श्रीमहादेव उवाच। साधु साधु त्वया पृष्टो विष्णोर्भगवत शिवे नाम्नां सहस्रं वक्ष्यामि मुख्यं त्रैलोक्यमङ्गलं। नारायणाय पुरुषोत्तमाय च नमो महात्मने विशुद्धसद्माधिष्ठाय महाहंसाय धीमहि। ॐ अस्य श्रीविष्णोः सहस्रनाम मन्त्रस्य महादेव ऋषिः परमात्मा देवता सूर्यकोटिप्रतिकाश इति बीजं गङ्गातीर्थोत्तमा शक्तिः प्रपन्ना शनिपञ्जर इति कीलकं वासुदेवं परं ब्रह्म इत्यङ्गुष्ठाभ्यां नमः। मूलप्रकृतिरिति तर्जनीभ्यां नमः। भूमहावराह इति मध्यमाभ्यां नमः। सूर्यवंशध्वजो राम अनामिकाभ्यां नमः। ब्रह्मादि कमलादि गदा सूर्य केशवमिति कनिष्ठाभ्यां नमः। शेष इति करतलकरपृष्ठाभ्यां नमः। दिव्यास्त्र इत्यस्त्रं सर्वपापक्षयार्थं सर्वाभीष्टसिद्ध्यर्थं श्रीविष्णोर्नाम सहस्रं जपे विनियोगः। अथ ध्यानं। विष्णुं भास्वत्किरीटाङ्गधवलयगणा कल्पहारोदराङ्घ्रिश्रोणिभूषं सुवक्षो मणिमकरमहाकुण्डलमण्डितासं हस्तोद्यचक्रशङ्खां भुजगदममलं पीत कौशेयवासो विद्युद्भासं समुद्यददिनकरसदृशं परमहस्तं नमामि। ॐ वासुदेवः परं ब्रह्म परमात्मा परात्परं परं ध्याम परं ज्योतिः परं तत्त्व परं पदं परं शिवं परो ध्येयः परं ज्ञानं परागतिः परमार्थ परं श्रेय परानन्द परोदयः परो व्यक्त परं व्योम परार्धः परमेश्वरः निरामयो निर्विकारो निर्विकल्पो निराश्रयः निरञ्जनो निरालम्बो निर्लेपो निर्वग्रह निर्गुणो निष्कलो अनन्तो अचिन्त्यो असावचलो अच्युतः अतीन्द्रियो अमितो अरोध्यो अनीहो अनीशो अव्ययो क्षयः सर्वज्ञः सर्वगः सर्वः सर्वदः सर्वभावनः सर्वशम्भुः सर्वसाक्षी पूज्य सर्वस्य सर्वदृक् सर्वशक्तिः सर्वसारः सर्वात्मा सर्वतोमुखः सर्वावासः सर्वरूपः सर्वादि सर्वदुःखः सर्वा सर्वतो भद्रः सर्वकारणकारणं सर्वातिशायकः सर्वाध्यक्षः सर्वेश्वरेश्वरः षड्विंशको महाविष्णु महागुह्यो महाहरिः नित्योदितो नित्ययुक्तो नित्यानन्दः सनातनः मायापतिर्योगपति कैवल्यपतिरात्मभुः जन्ममृत्युजरातीत कलातीतो भवातिगः पूर्णसत्यशुद्धबुद्धस्वरूपो नित्यचिन्मयः योगप्रियो योगमयो भवबन्धकमोचकः पुराणपुरुषः प्रत्यक्चैतन्यपुरुषोत्तमः। वेदान्तवेद्यो दुर्गेयस्तापत्रयविवर्जितः ब्रह्मविद्याश्रयोऽलङ्घन्यः स्वप्रकाशः स्वयंप्रभः सर्वेपेयौदासीन प्रणव सर्वतस्मः सर्वानवद्यो दुष्प्रापस्तूर्यस्तंसः परः कूटस्थः सर्वसंलिष्टो वाङ्मनोगोचरातिगः सङ्कर्षणः सर्वहरकालः सर्वभयङ्करः अनुलङ्घ्यः सर्वगतिमहारुद्रो दुरासदः मूलप्रकृतिरानन्दः प्रज्ञाता विश्वमोहनः महामायो विश्वबीजं परशक्ति सुखैकभुक् सर्वकाम्यो अनन्तशीलः सर्वभूतवशङ्करः अनिरुद्धः सर्वजीवो ऋषिकेशो मनपतिः निरुपाधिः प्रियो हंसोऽक्षरः सर्वनियोजकः ब्रह्मा प्राणेश्वरः सर्वभूतभृदेहनायकः क्षेत्रज्ञ प्रकृतिस्वामी पुरुषो विश्वसूत्रधृक् अन्तर्यामी त्रिधामान्तः साक्षी त्रिगुण ईश्वरः योगमृग्य पद्मनाभः शेषशायी श्रियपतिः श्रीसत्योपास्य पादाब्जोऽनन्तः श्रीः श्रीनिकेतनः नित्यवक्षः स्थलश्रीः श्रीनिधिः श्रीधरो हरिः रम्यश्रीनिश्चयश्रीदो विष्णुक्षीराब्धिमन्दिरः कौस्तुभोद्भासितो रसको माधवो जगदार्तिहा श्रीवत्सवक्षा निःसीमः कल्याणगुणभाजनं पीताम्बरो जगन्नाथो जगद्धाता जगत्पिता जगद्बन्धुर्जगत्स्रष्टा जगत्कर्ता जगन्निधिः जगदेकस्फुर्यवीर्यो नाहंवादी जगन्मयः सर्वाश्चर्यमय सर्वसिद्धार्थः सर्ववीरजित् सर्वामोघोद्यमो ब्रह्मरुद्राद्युत्कृष्टचेतनः शम्भो पितामहो ब्रह्मपिता शक्रादयाधीश्वरः सर्वदेवप्रियः सर्वदेवभृतिरनुत्तमः सर्वदेवैकशरणं सर्वदेवैकदैवतं यज्ञभुग्यज्ञफलदो यज्ञेशो यज्ञभावनः यज्ञत्राता यज्ञपुमान् वनमाली द्विजप्रियः द्विजैकमानदो हिंस्रः कुलदेवो असुरान्तकः सर्वदुष्टान्तकृत् सर्वसञ्जनानन्दपालकः सर्वलोकैकजठरः सर्वलोकैकमण्डलः सृष्टिस्थित्यन्तक्रीचक्री शार्ङ्गधन्वा गदाधरः शङ्खभ्रीनन्दकी पद्मपाणिर्गरुडवाहनः अनिर्देश्य वपुः सर्वः सर्वलोकैकपावनः अनन्तकीर्तिभिः श्रीशः पौरुषः सर्वमङ्गलः सूर्यकोटिप्रतिकाशो यमकोटिविनाशनः ब्रह्मकोटिजगत्स्रष्टा वायुकोटिमहाबलः कोटिन्दुजगदानन्दी शम्भुकोटिमहेश्वरः कुबेरकोटिलक्ष्मी वाछत्रुकोटिविनाशनः कन्दर्पकोटिलावण्यो दुर्गकोटिविमर्दनः समुद्रकोटिगम्भीरः तीर्थकोटिसमाहवयः हिमवत्कोटिनिष्कम्पः कोटिब्रह्माण्डविग्रहः कोट्यश्वमेघपापघ्नो यज्ञकोटिसमार्चनः सुधाकोटिस्वास्थ्यहेतुः कामधुकोटिकामदः ब्रह्मविद्याकोटिरूपः शिपिविष्टः शुचिश्रवाः विश्वभरंस्तीर्थपादः पुण्यश्रवणकीर्तनः आदिदेवो जगज्जैत्रो मुकुन्दकालनेमिः वैकुण्ठोऽनन्तमाहात्म्यो महायोगीश्वरेश्वरः नित्यतृप्तो निषद्भावो निशङ्को नरकान्तकः दीनानाथैकशरणं विश्वैकव्यसनापः जगत्क्षमाकृतो नित्यः कृपालुः सञ्जनाश्रयः योगेश्वरः सदोदीर्णो वृद्धियक्षयविवर्जितः अधोक्षजो विश्वरेताः प्रजापतिसमाधिपः शक्रब्रह्मार्चितपदः शम्भुर्ब्रह्मोधर्वधामगः सूर्यसुमेक्षणो विश्वभुक्ता सर्वस्य पारगः जगत्सेतुर्धर्मसेतुर्धरोऽरिष्टधुरन्धरः निर्ममोऽखिलोकेशो निसङ्गोऽद्भुतभोगवान् रम्यमायो विश्वविश्वो विश्वक्षेणो नगोत्तमः सर्वः श्रियः पतिर्देव्यः सर्वभूषणभूषितः सर्वलक्षणलक्षण्यः सर्वदैत्येन्द्रदर्पः समस्तदेव सर्वज्ञः सर्वदैवतनायकः समस्तदेवतादुर्गः। प्रपन्नाशनिपञ्जरः समस्तदेवकवचं सर्वदेवशिरोमणिः समस्तभवनिर्भिन्नो भगवान् विष्टरस्रवाः विभुः सर्वहितोऽप्यर्को हतारिः सुरतिप्रदः सर्वदैवतजीवेशो ब्राह्मणादिनियोजकः ब्रह्मा शम्भुपरार्धाढयो ब्रह्मज्येष्ठः शिशुः स्वराट् विराट् भक्तपराधीनः स्तुत्यः सर्वार्थसाधकः सर्वार्थकर्ता कृत्यज्ञः स्वार्थकृत्य सदोजितः सदा नव सदा भद्रः सदा शान्तः सदा शिवः सदा प्रियः सदा तुष्टः सदा पुष्टः सदार्चितः सदा पूतपावनाग्रो वेदगुह्यो वृषाकपिः सहस्रनामा त्रियुगश्च तमूर्तिश्चतुर्भुजः भूतभव्यभव्यनाथो महापुरुषपुर्वनः नारायणो मुञ्जकेशः सर्वयोगविनिश्रितः वेदसारो यज्ञसारः सामसारस्तपोनिधिः साध्यश्रेष्ठपुराण निष्ठा शान्तिपरायणः शिवस्त्रीशूलविध्वंसी श्रीकण्ठैकवरप्रदः नरकृष्णो हरिर्धर्मनन्दनो धर्मजीवनः आदिकर्ता सर्वसत्यः सर्वस्त्रीरत्नदर्पः विकालो जितकन्दर्प उर्वशी दृङ्गमुनीश्वरः आद्यकवीर्हयग्रीवः सर्ववागीश्वरेश्वरः सर्वदेवमयो ब्रह्मगुरुर्वागीश्वरीपतिः अनन्तविद्याप्रभवो मूलाविद्याविनाशकः सर्वार्हणो जगजाड्यनाशको मधुसूदनः अनन्तमन्त्रकोटिशः शब्दब्रह्मकपावकः आदिविद्वान् वेदकर्ता वेदात्मा श्रुतिसागरः ब्रह्मार्थवेदाभरणः सर्वविज्ञानजन्मभुः विद्याराजो ज्ञानराजो ज्ञानसिन्धुरखण्डिधिः मतस्य देवो महाशृङ्खो जगद्वीजवहितधृक् लीलाव्याप्तनीलाम्भोधीश चतुर्वेद प्रवर्तकः आदिकूर्मोऽखिलाधारस्त्रीणि कृतजगद्भवः अमरीकृतदेवोघः पीशोत्पत्तिकारणम् आत्माधारो धराधारो यज्ञाङ्गो धरणीधरः ऋण्याक्षहरः पृथ्वीपतिः श्राद्धादिकल्पकः समस्तपितृभीतिघनः समस्तपितृजीवनम् अव्यकव्येकभुग्भव्यो गुणभव्येकदायकः लोमातलीनजलधिः क्षोभिताशेषसागरः महावराहो यज्ञघनध्वंसनो याज्ञिकाश्रयः नरसिंहो दिव्यसिंहः सर्वारिष्टार्तिदुःखः एकवीरोऽद्भुतबलो यन्त्रमन्त्रैकभञ्जनं ब्रह्मादिदुस्सह ज्योतिर्युगान्तागण्यतिभीषणः कोटिवज्राधिकनखो गजदुष्प्रेक्षमूर्तिकृत् मातृचक्रप्रमथनो महामातृगणेश्वरः अचिन्त्योऽमोघवीर्याढयः समस्ताघुर्गस्मरः ऋण्यकष्पुच्छेदिकालः सङ्कर्षणः पतिः कृतान्तवाहनः सद्यः समस्तभयनाशनः सर्वविघ्नान्तकः सर्वसिद्धिदः सर्वपूरकः समस्तपातकध्वंसी सिद्धमन्त्राधिकाहवयः भैरवेशोऽरार्तिघनः कालकल्पो दुरासदः दैत्यगर्भस्राविनामा स्फुटब्रह्माण्डवर्जितः स्मृतिमात्राखिलत्राता भूतरूपो महाहरिः ब्रह्मचर्मशिरः पटदिक्पालोऽर्धाङ्गभूषणः द्वादशार्कशिरोधामा रुद्रशीर्षैकनूपुरः योगिनीग्रस्तगिरिजारतो भैरवतर्जकः वीरचक्रेश्वरोऽत्युग्रो यमारिकालसंवरः क्रोधेश्वरो रुद्रचण्डीपरिवादी सुदुष्टुभाक् सर्वाक्षः सर्वमृत्युश्च मृत्योर्मृत्युनिवर्तकः असाध्यः सर्वरोगघनः सर्वदुर्ग्रहसौम्यकृत् गणेशकोटिदर्पघ्नो दुःसहोऽशेषगोत्रः देवदानवदुर्धर्षो जगद्भक्ष्यप्रदपिता समस्तदुर्गतित्राता जगद्भक्षकभक्षकः उग्रेशोऽसुरमार्जारः कालमूषकभक्षकः अनन्तायुधदोर्दण्डो नृसिंहो वीरभद्रजित् योगिनीचक्रगुह्येशः शक्रारी पशुमांसभुक् रुद्रो नारायणो मेषरूपशङ्करवाहनः मेषरूपी शिवत्राता दुष्टशक्तिसहस्रभुक् तुलसीवल्लभो वीरोऽचिन्त्यमायोऽखिलेष्टदः महाशिवः शिवो रुद्रो भैरवैककपालभृत् बिलचक्रेश्वरस्व क्रो दिव्यमोहनरूपधृक्। गौरी सौभाग्यदो मायानिधिर्मायाभयापः ब्रह्मतेजोमयो ब्रह्मश्रीमयश्च त्रयीमयः सुब्रह्मण्यो बलिहंसी वामनोऽदितिदुःखः उपेन्द्रो नृपतिर्विष्णुः कश्यपान्वयमण्डनः बलिस्वराज्यदः सर्वदेवविप्रात्मदोच्युतः उरुक्रम सतीर्थपाद स्त्रीदशश्च त्रिविक्रमः व्योमपादः स्वपादाम्भः पवित्रीत जगत्त्रयः ब्रह्मेशाद्यभिवन्द्या गृध्रद्रुतकर्माद्रिधारणः अचिन्त्याद्भुतविस्तारो विश्ववृक्षो महाबलः बहुमूर्धा पराङ्गच्छिद् भृगुपत्नी शिरोहरः पापस्तेयः सदा पुण्यो दैत्येशो नित्यखण्डकः पूरिताखिलदेवेशो विश्वार्थे कावतारकृत अमरो नित्यगुप्तात्मा भक्तचिन्तामणिः सदा वरद कार्तवीर्यादिराजराज्य प्रदोऽनघः विश्वशलाघ्यो अमिताचारो दत्तात्रेयो मुनीश्वरः परशक्तिसमायुक्तो योगानन्दमदोन्मदः समस्तेन्द्रारितेजो हृत्परमानन्दपादपः अनुसूयागर्भरत्नो भोगमोक्षसुखप्रदः जमदग्निकुलादित्यो रेणुका अद्भुतशक्तिहत मातृहत्याघनिर्लेपः स्कन्दजीद्विजप्रराज्यदः सर्वक्षत्रान्तकृद्वीरदर्पः कार्तवीर्यजित् योगी योगावतारश्च योगीशो योगतत्परः परमानन्ददाता च शिवाचार्य यशः प्रदः भीमः परशुरामश्च शिवाचार्येकविश्वभुः शिवाखिलज्ञानकोशी भीष्माचार्योऽग्निदैवतः द्रोणाचार्य गुरुविश्वरजैत्रधन्वा कृतान्तकृत अद्वितीयतमोमूर्तिर्ब्रह्मचर्यकदक्षिणः मनुश्रेष्ठः सतां सेतुर्महीयान् वृषभो विराट आदिराजः क्षितिपिता सर्वरत्नकदोहकृत पृथुजन्मादेयकदक्षो हरिः श्रीकीर्तिः स्वयं धृतिः जगद्वृत्तिर्प्रदश्चक्रवर्ती श्रेष्ठो दुरस्त्रधृक् सनकादिमुनिप्रापद् भगवद्भक्तिवर्धनः वर्णाश्रमादि धर्माणां कर्ता वक्ता प्रवर्तकः सूर्यवंशध्वजारामो राघवः सद्गुणार्णवः ककुतस्थ वीरताधर्मो राजधर्मधुरन्धरः नित्यसुस्थाशयः सर्वभद्रग्राही शुभैकद्यक् नवरत्नं रत्ननिधिः सर्वाध्यक्षो महानिधिः सर्वश्रेष्ठाश्रयः सर्वशस्त्रास्त्रग्रामवीर्यवान् जगद्वंशी दाशरथिः सर्वरत्नाश्रयो नृपः धर्मः समस्तधर्मस्थो धर्मद्रष्टाखिलार्तिहरित् अतीन्द्रो ज्ञानविज्ञान पारदश्वाक्षमाम्बुधिः सर्वप्रकृष्टः शिष्टेष्टो हर्षशोकाद्यनाकुलः पित्राज्ञा त्यक्तसाम्राज्यः सपत्नोदयनिर्भयः गुहादेशार्पितैश्वर्यः शिवस्पर्धा जटाधरः चित्रकूटाप्तरत्नाद्रि जगदीशो रणेचरः यथेष्टामोघशस्त्रास्त्रो देवेन्द्रतनयाक्षिः ब्रह्मेन्द्रादीनतैशिको मारीचघ्नो विराधः ब्रह्मशापहताशेष दण्डकारण्यपावनः चतुर्दशसहस्राख्य रक्षोघ्नेकशरैकभृत् खरारिस्त्रीशिरोहन्ता दूषणघ्नो जनार्दनः जटायुसोऽग्निगतिद कबन्धस्वर्गदायकः लीलाधनुकोटे पास्तदुन्दुभ्यस्थि महाचयः सप्ततालव्यथाकृष्टा ध्वजपातालदानवः सुग्रीवराज्यदो धीमान् मनसेवाभयप्रदः हनुमद्रुदमुख्येशः समस्तकपिदेहभृत् अग्निदैवत्यबाणेकव्या कुलीकृतसागरः स्मलेच्छकोटिवाणेकशुष्क निर्दग्धसागरः सनागदैत्यधामे कन्या कुलीकृतसागरः समुद्रा अद्भुतपूर्वैकबद्ध सेतुर्यशोनिधिः असाध्य साधको लङ्कासमूलोत्कर्षणः। ददर्श दक्षिणः वरद्यप्त जनस्थान पौलस्त्य कुलकृन्तनः। रावण घन प्रहस्त छित कुंभकर्णादि भीदुग्रह रावणैकमुखचेता निशङ्कन्द्रैकराज्यदः स्वर्गास्वर्गत्व विच्छेदि देवेन्द्रादिन्द्रताहरः रक्षो देवत्वरिधर्माधर्महर्म्य पुरुष्टुतः नातिमात्रदशास्या हृद्यतराज्य विभीषणः सुधासृष्टिमृताशेष स्वसैन्य जीवनैककृत देव ब्राह्मण नामेकधाता सर्वामरार्चितः ब्रह्मसूरेन्द्र्यदादिवन्द्योऽर्चितः सतां प्रियः अयोध्याखिलराज्यारः सर्वभूतमनोहरः स्वाम्यतुल्यकृपादतो हीनोत्कृष्टैकसत्प्रियः स्वपक्षादिन्यायदर्शी हीनार्थोऽधिकसाधकः व्याधव्याजानुचितकृतावकोऽखिलतुष्टिकृत पार्वत्याधिकयुक्तात्मा प्रियात्यक्तसुरारिजित साक्षात् कुशलसदमेन्द्रा अग्निनाथोपराजितः कौशलेन्द्रो वीरबाहु सत्यार्थ सत्यक्तसोदरः यशोदानन्दनो नन्दी धरणीमण्डलोदयः ब्रह्मादिकाम्य सान्निध्य सनाथी कृतदैवतः ब्रह्मलोकाप्तचाण्डालाद्य शेषप्राणिसार्थपः स्वर्णीतगर्द्यभस्वादि चिरार्योध्यावलेककृत रामाद्वितीय सौमित्री लक्ष्मण प्रहतेन्द्रजित् विष्णुभक्ता शिवाः क्षितपादुका राज्य निर्वृतः भरतो असह्य गन्धर्वकोटिघ्नो लवणान्तकः शत्रुघ्नो वैद्यराडार्युवेद गर्भौषधिपतिः नित्यानित्याकरो धन्वन्त्रीर्यज्ञो जगधरः सूर्यविघ्नः सुराजीवो दक्षिणेशो द्विजप्रियः छिन्नमूर्धोपदेशार्कतनूजकृतमैत्रिकः शेषाङ्गस्थापितनरः कपिलः कर्द्यमात्मजः योगात्मकध्यानभङ्गसगरात्मज भस्मकृत धर्मो विश्वेन्द्रसुरभिपतिः शुद्धातं भावितः शम्भु त्रिपुरदाहेक स्थैर्य विश्वरथोधतः विश्वात्मा अशेषरुद्रार्थ शिरश्छेदाक्षताकृतिः वाजपेयादीनामग्निर्वेदधर्मपरायणः श्वेतद्वीपपतिः साङ्ख्यप्रणेता सर्वसिद्धिराट् विश्वप्रकाशितध्यानयोगो मोहोत्तमिश्रः भक्तशम्भुजितो दैत्यामृतवापी समस्तपः महाप्रलय विश्वैको अद्वितीयोऽखिलदैत्यराट् शेषदेवः सहस्राक्षः सहस्राङ्घीरशिरोभुजः फणिफणिफणाकार्यो जिताभ्यबुद्धक्षितिः कालाग्निरुद्रजनको मुसलास्त्रो हलायुधः नीलाम्बरो वारुणीशो मनोवाकयादोषः स्वसन्तोषतृप्तिमात्रः पातितैकदशाननः बलिसंयमनो घोरो रोहिणेयः प्रलम्बः मुष्टिकघनो द्विविधः कालिन्दीभेदनो बलः रेवतीरमण पूर्वभक्तिरेवाच्युतग्रजः देवकी वसुदेवत्थो अदिति कश्यपनन्दनः वार्ष्णेयः सात्वतां श्रेष्ठः शौर्यदुकुलोद्वः नराकृति पूर्णब्रह्मसव्यसाची परं तपः ब्रह्मादिकामना नित्य जगत्पर्वतशैशवः पूतनाघ्नः शकटभिद्यमलार्जुनभञ्जनः वत्सासुरारिकेशिघ्नो धेनुकारी गवीश्वरः दामोदरो गोपदेवो यशोदानन्दकारकः कालीयमर्द्यनः सर्वगोपगोपीजनप्रियः लीलागोवर्धनधरो गोविन्दो गोकुलोत्सवः अरिष्टमथनकामोन्मत्तगोपी विमुक्तिदः सद्य कुवल्यापीठघाती चाणूरमर्दनः कंसारिरुग्रसेनाधिराज्यस्थाप्य रिहामरः सुधर्माङ्कितभूलोको जरासन्धवलान्तकः त्यक्तभक्तजरासन्ध भीमसेन यशप्रदः सान्दीपनी मृत्तापत्यदाता कालान्तकादिजित् रुक्मिणीरमणो रुक्मीशासनो नरकान्तकृत समस्तनरकत्राता सर्वभूपति कोटिजित् समस्तसुन्दरीकान्तो असुरारी गरुडध्वजः एकाकिजित रुद्राकमरुदापोऽखिलेश्वरः देवेन्द्रदर्पः कल्पद्रुमा अलङ्कितभूतलः। बाणबाहुसहस्रचित् स्कन्धाद्रिगणकोटिजित् लीलाजित् महादेवो महादेवेकपूजितः इन्द्रार्थार्जुननिर्भृत सूर्ययद निर्भर्तर पाण्डवेकधृत काशीराजशिरश्छेदा रुद्रशक्तेकमर्दनः विश्वेश्वरप्रसादाढयः काशीराजसुतार्दनः शम्भुप्रतिज्ञापाता च स्वयंभूगणपूजकः काशीशगणकोटिघनो लोकशिक्षद्विजार्चकः शिवतीव्रतपोवश्यः पुरा शिववरप्रदः गयासुरप्रतिज्ञाधृक् श्वासशङ्करपूजकः शिवकन्याव्रतपतिः कृष्णरूपः शिवारिहा महालक्ष्मीर्वर्पूर्गौरीत्राणो देवलवातः विनिद्रमुचुकुन्दैकब्रह्मास्त्र युवनाश्वहरित अक्रूरो अक्रूरमुख्यैक भक्तस्वच्छन्दमुक्तिदः सबलस्त्रीजलक्रीडामृतवापी कृतार्णवः यमुनापतिरानीतपरिणीत द्विजात्मकः त्रिदामशङ्कुभक्तार्थं भूम्यानीतेन्द्रभैरवः दुर्वृत्तशिशुपालेकमुक्तिको द्वारकेश्वरः आचाण्डालादिकसम्प्राप्य द्वारकानिधिकोटिकृत ब्रह्मास्त्रदग्धगर्भस्थ परीक्षिञ्जीवनेककृत परिणीतद्विजसुतानेतार्जुन मदापः गूढमुद्राकृतिग्रस्त भीष्माद्यखिलगौरवः पार्थार्थखण्डिताशेषव्यास्त्र पार्थमोहभृत ब्रह्मसापच्छल धवस्त्याद वो विभवावः अनङ्गो जितगौरीशो रतिकान्तः सदेपसिप्तः पुष्पेषु विश्वविजयी स्मरकामेश्वरीपतिः उषापतिर्विश्ववहेतुर्विश्वतृप्तोऽधिपुरुषः चतुरात्मा चतुर्वर्णश्चतुर्वेदविधायकः चतुर्विश्वैकविश्वात्मा सर्वोत्कृष्टासुकोटिषु आश्रयात्मा पुराणर्षिरव्यासः शास्त्रसहस्रकृत महाभारतनिर्माता कवीन्द्रो बादरायणः कृष्णद्वैपायनः सर्वपुरुषार्थबोधकः वेदान्तकर्ता ब्रह्मेकव्यञ्जक पुरुवंशकृत बुद्धो ध्यानजिताशेषदेवदेवो जगत्प्रियः निरायुधो जगजैत्रः श्रीधनो दुष्टमोहनः दैत्यदेवबहिष्कर्ता वेदार्थश्रुतिगोपकः शुद्धोदरनिर्नष्टदिष्टः सुखदः सदसत्पतिः यथा योग्याखिलकृपः सर्वशून्योऽखिलेष्टदः चतुष्कोटिपृथक्तत्वं प्रज्ञापारमितेश्वरः पाषण्डश्रुतिमार्गेण पाषण्डश्रुतिगोपकः कल्की विष्णुयश पुत्रकलिकालविलोपकः समस्तमलेच्छहस्तघनः सर्वशिष्टद्विजातिकृत सत्यप्रवर्तको देवद्विजदीर्घक्षुधापः अश्वरावादी वेदेन पृथ्वीदुर्गतिनाशनः सद्य क्षमानन्तलक्ष्मी त्रिनष्ट निःशेषधर्मकृत अनन्तस्वर्गगयागेकहेमपूर्णाखिलद्विजः असाध्यैकजगच्छास्ता विश्ववन्द्यो जयध्वजः आत्मा तत्त्वाधिपकर्तृश्रेष्ठो विधिरुमापतिः भर्तुः श्रेष्ठ प्रजेशाग्र्यो मरीचिजनकाग्रणिः कश्यपो देवरादिन्द्र प्रह्लादो दैत्यराट शशि नक्षत्रेशो रविस्तेजः श्रेष्ठः शुक्रः कवीश्वरः महर्षिराड भृगुर्विष्णुरादित्येशो बलिः स्वराट् वायुर्वहिनः शुचिः श्रेष्ठः शङ्करो रुद्राड गुरुः विश्वद्वतमश्चित्रथो गन्धर्वायो वसुतमः वर्णादिग्र्या स्त्रीगौरी शक्त्यज्ञाश्रीश्च नारदः देवर्षिराट् पाण्डवाग्र्यो अर्जुनो नारदवादराट् पवन पवनेशानो वरुणो यात् साम्पतिः गङ्गातीर्थोत्तमोद्धृतछत्र काग्र्यवरोसधम् अन्नं सुदर्शनाश्राग्र्यो वज्रप्रहणोत्तमम् उच्चैः श्रवा वाजिराज ऐरावत इभेश्वरः अरुन्धत्तेकपत्नीशो हयसत्थो। अथोऽशेषवृक्षराट् अध्यात्म विद्या विद्यात्मा प्रणवछन्दसांवरः मेरुर्गिरेरपतिमार्गो सामाग्र्यः कालसत्तमः दीनाद्यात्मा पूर्वसिद्धिः कपिलः सामवेदराट् तार्क्ष्य खगेन्द्र ऋत्वग्र्यो वसन्तः कल्पपादपः दातृश्रेष्ठ कामधेनुरार्तिनाघ्र्यः सुरोत्तमः चिन्तामणिर्गुरुश्रेष्ठो माता ईततं पिता सिंहो मृगेन्द्रो नागेन्द्रो वासुकीव्रभूधरो नृपः वर्णेशो ब्राह्मणश्चान्त करुणाग्र्य नमो नमः। इत्येतद्वासुदेवस्य विष्णोनां सहस्रकं सर्वापराधशमनं परं भक्तिविवर्धनम् अक्षय ब्रह्मलोकादि सर्वार्थे पत्तेकसाधनं विष्णुलोके कसोपानं सर्वदुःखविनाशनं समस्तसुखदं सत्यं परनिर्वाणदायकं कामक्रोधादिनिःशेषमनोमलविशोधनं शान्तिदं पावन नृणां महापातकीनामपि सर्वेषां प्राणिनामाशु सर्वाभीष्टफलप्रदं सर्वविघ्नप्रशमनं सर्वारिष्टविनाशनं घोरदुःखप्रशमनं तीव्र दारिद्र्यनाशनं तापत्रयापहं गुह्यं धनधान्ययशकरं सर्वैश्वर्यप्रदं सर्वसिद्धिदं सर्वकालदं तीर्थयज्ञतपोदानव्रतकोटिफलप्रदम् अप्रज्ञजाड्यशमनं सर्वविद्याप्रवर्तकं राज्यदं राज्यकामानां रोगिणां सर्वरोगनुवन्ध्यानां सुतदश्चासु सर्वश्रेष्ठफलप्रदम् अस्त्रग्रामविषध्वंसि ग्रहपीडाविनाशनं माङ्गल्यं पुण्यमायुष्यं श्रवणात् पठनाञ्जपात् सकृदस्याखिला वेदाः शाङ्गा मन्त्राश्च कोटिशः पुराणशास्त्रं स्मृतयः पठिता पाठितास्तथा जपत्वास्य श्लोकार्धं पादं वा पठत्प्रिये नित्यं सिद्ध्यति सर्वेषां चिरात् किमुतोऽखिलं प्राणेन सदृशं सद्य प्रत्यहं सर्वकर्मसु इदं भद्रे त्वया गोप्यं पाठ्यं सर्वार्थैकसिद्धये नावैष्णवाय दातव्यं विकल्पो हतात्मने भक्तिश्रद्धाविहीनाय विष्णुसामान्यदर्शिने देयं पुत्राय शिष्याय शुद्धाय हितकाम्यया मत्प्रसादारितेनेदं गृहीष्यन्त्यल्पमेधसः कलो सद्य फलं कल्पग्राममेष्यति नारद लोकानां भाग्यहीनानां येन दुःखं विनश्यति क्षेत्रेषु वैष्णवेष्वतदार्यावर्ते भविष्यति परं सत्य नास्ति विष्णो परं सत्य नास्ति विष्णो परं पदं नास्ति विष्णोः परं ज्ञान नास्ति मोक्षो हयवैष्णवः नास्ति विष्णो परो मन्त्रो नास्ति विष्णो परं तपः नास्ति विष्णो परं ध्यानं नास्ति मन्त्रो हयवैष्णवः किं तस्य बहुभिर्मन्त्रे किं जपेर्बहुविस्तरेः वाजपेयसहस्रे किं भक्तिर्यस्य जनार्दने सर्वतीर्थमयो विष्णुः सर्वशास्त्रमय प्रभुः सर्वक्रतुमयो विष्णुः सत्यं सत्यं वदाम्यहम्। आब्रह्मसार सर्वस्वं सर्वमेतन्मयोदितं। श्रीपार्वत्युवाच धन्यासम्य अनुगृहीतास्मि कृतार्था अस्मि जगद्गुरो यन्मयेदं श्रुतं स्तोत्रं त्वद्रहस्यं सुदुर्लभम् अहो बत महत्कष्टं समस्तसुखदे हरौ विद्यमानेऽपि सर्वेषे मूढा क्लिश्यन्ति संसृतौ यमुदिश्य सदा नाथो महेशोऽपि दिगम्बरः जटिलो भस्मलिप्ताङ्गसत्पस्वी वीक्षितो जनैः अतो अधिको न देवोऽस्ति लक्ष्मीकान्तान् मधुद्विषः यतत्त्वश्चिन्त्यते नित्यं त्वया योगीश्वरेण हि अत परं किम् अधिकं पदं श्रीपुरुषोत्तमात् तं विज्ञायतान् मूढा यजन्ते ज्ञानमानिनः मुसितास्मि त्वया नाथ चिरं यद्यमीश्वरः प्रकाशितो न मे यस्य दत्ताद्या दिव्यशक्त्यः अहो सर्वेश्वरो विष्णुः सर्वदेवोत्तमोत्तमः। भवदादिगुरुर्मूढैः सामान्य इव लक्ष्यते। महीयसां हि माहात्म्यं भजमानान् भजन्ति चेत् द्विशतोऽपि तथा पापानुपेक्ष्यन्ते क्षमालयाः। मयापि बाल्ये स्वपितुः प्रजारिष्टा बुभुक्षिताः दुःखादशक्ताः स्वम्पोष्टुं श्रिया नाध्यासिताः पुरा त्वया संवर्धिताभिश्च प्रजाभिर्विबुद्धादयः। विशसद्भिः स्वशक्त्याद्या ससुहरिन्मित्रबान्धवाः त्वया विना च देवत्वं धैर्यं क्व परिग्रह। सर्वे भवन्ति जीवन्तो यातनाः शीर्षि स्थिताः तामृतेनैव धर्मार्थे कामो मोक्षोऽपि दुर्लभः। क्षुधितानां दुर्गतानां कुतो योगसमाधयः। सा च संसारसारिका सर्वलोकैकपालिका वश्या सा कमला यस्य त्यक्त्वा त्वामापि शङ्कर। श्रिया धर्मेण शौर्येण रूपेणार्वजवसम्पदा सर्वातिशयवीर्येण सम्पूर्णस्य महात्मनः। कस्तेन तुल्यतामेति देवदेवेन विष्णुना यस्या शासक भागेन विना सर्वं विलीयते जगदेत तथा प्राहुर्दोषा एतद्विमोहिताः। नास्य जन्म जरा मृत्युर्नाप्राप्यं वार्थमेव वा तथापि कुरुते धर्मान् पालनाय सतां कृते विज्ञापये महादेवं प्रणम्येकमहेश्वरम्। अवधार्यं तथा साहं कान्तकामद शाश्वत कामाद्यासक्तचित्तत्वात् किन्तु सर्वेश्वर प्रभो त्वन्मयत्वात् प्रसादाद्वा शक्नोमि पठितुं चेत् विष्णो सहस्रनाम मे तत् प्रत्यहं वृषभध्वज नाम्नेकेन तु येन स्यात् फलं ब्रूहि मे प्रभो। श्रीमहादेव उवाच। राम रामेति रामेति रमे नामे मनोरमे सहस्रनाममिता तुल्यं राम नाम वरानने। अतः सर्वाणि तीर्थानि जलं चैव प्रयागजं विष्णोर्नाम सहस्रस्य कलार्नार्हन्ति षोडशीं। श्रीनारदपञ्चरात्रोक्तं श्रीविष्णोर्नाम सहस्रं सम्पूर्णम्।